अस्मत् श्री गुरुचरणारविन्दाभ्यां नमः। श्रीरामचन्द्रपरब्रह्मणे नमः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिराङ्गरुं टीकां सुसरितां गुरुवे तर्कसङ्ग्रहदीपिका। इदानीं पदार्थानन्तरं द्रव्यविषये चिन्तनं। तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालविदात्मा मनांसि न वैव। एतत् अस्माभिः तर्कसङ्ग्रहे एव पठितमासीत्। द्रव्याणि नव एव। पृथिवी, अप्, तेजः, वायु, आकाश, काल, दिक्, आत्मा, मनः इति नव एव। अत्रापि नव एव संख्याकः। अत्रापि विभागः इत्युक्ते विभागः न गुणः। अत्रापि द्रव्यं विभजते इति उक्तं खलु। द्रव्यं विभजते इत्यत्र विभागः न गुणः। यतः विभागः संख्यागुणः द्रव्येषु एव वर्तते, संख्यात्मकगुणः। अतः सप्तसंख्या तत्र यदा उक्तम् अदेव अत्र नवसंख्या अपि न गुणः। अत्रापि नवत्वं किं भवति? अपेक्षाबुद्धिविशेषविषयत्वमेव भवति। अतः अत्रापि अस्माभिः किं स्वीकरणीयं? तत्र पृथिव्यादि नवभेदक अभाववत्वं तदैव पृथिव्यादि तदेव द्रव्यादिसत्ता अन्यतमत्वं यदा अस्माभिः स्वीकृतं तदेव अत्रापि पृथिव्यादि नव अन्यतमत्वम् इत्येव स्वीकरणीयं भवति। द्रव्यादिमध्ये द्रव्याणि नव एव इति अन्वयः। कानि तानि इत्यतः पृथिव्यादि। कानि तानि इत्युक्ते पृथिवी एकम्, अप् एकं, तेजः तृतीयं, वायु चतुर्थम्, आकाशं पञ्चमं, कालं षष्ठमं, दिक् सप्तमम्, आत्मा अष्टमं, मनः नवमम् इति कानि तानि इत्युक्ते पृथिव्यादिरूपेण नवद्रव्याणि उक्तमेव। तदा ननु इति यदा उच्यते तत्र पूर्वपक्षः वर्तते इत्यर्थः। वादी भद्रं न पश्यते इति अस्माभिः दृष्टमेव खलु। अतः यदा वयं वदामः नवद्रव्याः तदा सः वदति न तमसः दस्मद्द्रव्यस्य विद्यमानत्वात् कथं नवद्रव्याणि? तमः इति वर्तते खलु, सः दस्मद्रव्यं भवितुम् अर्हति। भवान् कथं नव एव द्रव्याणि इति वक्तुं शक्यते इति। यतः तथा हि नीलं तमः चलति इति अबाधितप्रतीतिबलात् नीलारूपाधारतया क्रियाधारतया च द्रव्यत्वं तावत् सिद्धम्। यदि सः तमः द्रव्यम् इति स्वीकरणीयम् इति वदति चेत् प्रथमं तमसः द्रव्यत्वं साधनीयं भवति। अनन्तरं तमसः द्रव्यत्वम् अन्यक्लुप्तेषु द्रव्येषु अन्तर्भूतः नास्ति इति साधनीयं भवति। तदैव अतिरिक्तद्रव्यस्य तत्र वक्तुं शक्यते। अतः यः उदाहरणं वदति तमः खलु चलन्नीलं परापरविभागवत् प्रसिद्धद्रव्यवैधर्यात् नवभ्यो भेत्तुमर्हति इति श्लोकमस्ति। तमः खलु चलन् नीलम् इति श्लोकम् अस्ति। नीलं तमः चलति इति अबाधितप्रतीतिः। सर्वत्र कस्यापि भूते नीलं तमः चलति, तत्र बाधा किञ्चिदपि नास्ति, सर्वे अपि अङ्गीकुर्वन्ति एव। तादृशः प्रतीतिः, तत्र प्रतीतिः इत्युक्ते प्रतीयमानः विषयः एवम् अस्माकं दृश्यते, एवं प्रतीयमानः इत्युक्ते तत्र भ्रमः इत्येव अर्थः भवति। प्रतीयमानः बलात्, प्रतीतिबलात् तत्र नीलं रूपम् इत्युक्तं खलु। नीलम् इत्युक्ते कृष्णवर्णम् अपि नीलम् इत्येव वदन्ति। अतः कृष्णं रूपम् अस्ति, कृष्णरूपम् अस्ति। चलत्, तमः चलति इति क्रिया अपि अस्ति। क्रिया रूपं गुणः, रूपम् अथ च क्रिया कुत्र वर्तते? द्रव्येषु एव वर्तते खलु। द्रव्याश्रयाः एव खलु गुणाः क्रियाश्च। अतः तत्र द्रव्यत्वं सिद्ध्यति तमसः। तमसि द्रव्यत्वं क्रियात्वमपि वर्तते, रूपत्वमपि वर्तते। अतः तमः द्रव्यम् इति द्रव्यत्वसिद्धिः कर्तव्या। अतः क्रियाधारतया च, नीलरूप आधारतया क्रियाधारतया च द्रव्यत्वं तावत् सिद्धं, द्रव्यत्वं सिद्ध्यति तत्र तमसः इदानीं वदति नवद्रव्येषु, उक्तनवद्रव्येषु तस्य अन्तर्भावः कथं न भवति इति व्याख्यानं करोति। तत्र
तमसः न आकाशादि पंचके अंतर्भावः रूपवत्वात्। आकाशादि पंचकं किम्? आकाशं, काल, दिक्, आत्मा, मनः इति खलु पंचकं। तेषु रूपं नास्ति, किन्तु तमसि रूपम् अस्ति, नीलरूपम् अस्ति, कृष्णरूपम् अस्ति खलु। अतः रूपवत्वात् तेषु पञ्चसु तत्र अन्तर्भावः न भवति तमसः। अत एव न वायौ, वायुवपि एवमेव, वायुवपि रूपं नास्ति खलु, रूपरहितः स्पर्शवान् इति। तावदेव स्पर्शाभावात् तमसि स्पर्शः वर्तते वा इति चेत् तमसि स्पर्शाभावः अपि स्पर्शः नास्ति, स्पर्शाभावः एव वर्तते। सदा गतिमत्वाच्च सदा गतिमत्वाभावाच्च वायुः सदा गतिमान् भवति, किन्तु तमसि सदा गति भवति वा इत्युक्ते न। यदा तमः भवति तदेव तमः भवति, सर्वदा सर्वत्र तमः भवति इति नास्ति, किन्तु वायुः सर्वदा सर्वत्र प्रचलत्येव, प्रसरत्येव। अतः वायुः अपि नास्ति। नापि तेजसि, यदि तेजसि अन्तर्भावः भवति वा इत्युक्ते तेजसि नास्ति। किमर्थम् इत्युक्ते तेजसि भास्वरशुक्लरूपं वर्तते, उष्णस्पर्शवत्वं वर्तते। तमसि कृष्णरूपमेव वर्तते, भास्वरशुक्लरूपं नास्ति, उष्णस्पर्शवत्वं स्पर्शवत्वमेव नास्ति, उष्णस्पर्शवत्वं तु नास्ति एव। अतः तेजस्यपि तस्य अन्तर्भावः न भवति। नापि जले, यदि जले अन्तर्भावः भवति वा इत्युक्ते जले शीतस्पर्शः वर्तते, तमसि शीतस्पर्शः नास्ति। जले अभास्वरशुक्लरूपं वर्तते, अत्र तु नीलरूपं वर्तते, अतः जले अपि अन्तर्भावः नास्ति। इति रूपत्वात् पृथिव्याम् अन्तर्भूतः भवति वा, अन्तर्भावः भवति वा तस्य तमसः इत्युक्ते तदपि न। यतः पृथिव्यां रूपिद्रव्याणि इत्युक्ते पृथिवी, अप्, तेजः त्रयः खलु। अत्र यद्यपि रूपिद्रव्यं पृथिवी भवति, तथापि पृथिव्यां गन्धः वर्तते, स्पर्शः अपि वर्तते। तमसि गन्धः अपि नास्ति, स्पर्शः अपि नास्ति, अतः पृथिव्यामपि अन्तर्भावः नास्ति। अतः तस्मात् तमः दशमद्रव्यम् इति चेत्, अतः तमः दशमद्रव्येण स्वीकरणीयं। यतः मया उक्तं द्रव्यत्वं कथं सिद्ध्यति इति, पृथक्द्रव्येषु कथं नान्तर्भूतः भवति इत्यपि उक्तं, साधितं मया। अतः तमसः दशमद्रव्यत्वरूपेण स्वीकरणीयम् इति पूर्वपक्षस्य वादः। तदा नैयायिकः वदति न, एवं नास्ति इति सः वदति। किं? तमसः तेजोभावरूपत्वात्। तमः इत्युक्ते अन्यत् किञ्चिदपि नास्ति, यदस्माकम् उक्तं तेजः इति उक्तं खलु, तेजसः अभावः एव तमः। तमसः तेजसः अभावरूपत्वात्। यदि अभावः इति वर्तते, अतः तमसः पदार्थत्वं तु सिद्ध्यति, किन्तु द्रव्यत्वं न सिद्ध्यति, अत्र अतिरिक्तद्रव्यत्वं। तमसः तेजः अभावरूपत्वात्, तदा हि तमो हि न रूपिद्रव्यं। यद्यपि भवान् वदति तमः रूपिद्रव्यं न भवति, कथम्? आलोक असहृत चक्षुर्ग्राह्यत्वात् आलोकाभाववत् इति, एतद् अनुमानं भवति। न रूपिद्रव्यम् अरूपद्रव्यं, तमः अरूपिद्रव्यम्। आलोकासहकृतचक्षुर्ग्राह्यत्वात् आलोकाभावोऽपि इति दृष्टान्तः। तमः पक्षः न अरूपिद्रव्यम् इति साधनीयं भवति, आलोक असहृतचक्षुर्ग्राह्यत्वात्। यतः यदि रूपम् अस्ति, यदि रूपिद्रव्यं भवति, यदा चक्षुषा पश्यामः आलोकेन तत्र ग्रहणं भवति। आलोकं विना यदि चक्षुषी अस्ति, वयं पश्यामः, वयम् इदं वदामः चेत् तस्य दर्शनं न भवति, प्रत्यक्षः न भवति। यद्यपि महत्त्वम् अस्ति, उद्भूतरूपमपि अस्ति, तदापि आलोकसहकृतेनैव चक्षुषी प्रत्यक्षं भवति रूपिवद्रव्यं। किन्तु तमसः दर्शनार्थम् आलोकसहकृतम् आवश्यकं वा इति चेत् न। यतः आलोक असहकृतचक्षुर्ग्राह्यत्वम् अस्ति। आलोकेन वयं तमसः दर्शनार्थं प्रत्यक्षं वयं द्रष्टुम् एवं करणीयं नास्ति, चक्षुषः आलोकन करणीयं नास्ति, तदापि प्रयत्नं विनापि तमसः प्रत्यक्षं स्यादेव। अतः तदा सः पूर्वपक्षवादी वदति रूपवद्द्रव्यत्व अभावः भवतु, आलोक असहृतचक्षुर्ग्राह्यत्वं भवतु, किन्तु रूपवद्द्रव्यत्व अभावः नास्तु इति व्यभिचारशङ्कां जगति। व्यभिचारः इत्युक्ते
हेतुः अस्तु किन्तु साध्यं मास्तु। अत्र साध्यं किं रूपवद् द्रव्यत्वा अभावः खलु तद् नास्तु तमसि रूपवद् द्रव्यत्व अभावः अस्तु किन्तु आलोक सहकृतचक्षुग्राह्यत्वं नास्तु मास्तु इति तेषां वादः। तत्र तदेव व्यभिचारशङ्का इति। अनुकूलतर्कः किं भवति वयं किं वदामः यदि रूपवद्द्रव्यं स्यात् आलोकसहकृता चक्षुषा एव गृह्यते इति अस्माकं वादः। तदा सा वदति रूपिद्रव्यचाक्षुषप्रमायाम् आलोकस्य एव कारणत्वं खलु इत्युक्ते तदा यदि द्रव्यचाक्षुषं प्रति आलोकं न स्यात् तदा रात्रवपि घटादीनां प्रत्यक्षः भवेत्। तदा किमर्थम् अस्माकं टार्च् या दीपस्य करदीपस्य आवश्यकता भवति। द्रव्यचाक्षुषा आलोकं न स्यात् तर्हि रात्रवपि प्रतीयेत तस्य चक्षुषा प्रतीयेत खलु इति अस्माकं वादः। व्याघाततर्केण वयं तत्र निरोधं कुर्मः। तत्र रूपिद्रव्यचाक्षुषप्रमायाम् आलोकस्य कारणत्वात् इति एव अस्माकम् अनुमानः तत्र वर्तते, प्रमाणं वर्तते। तस्मात् प्रौढप्रकाशतेजः सामान्य अभावः एव तमः। अतः प्रौढप्रकाशं भास्वरशुक्लरूपं खलु तेजस्य, तस्य प्रौढप्रकाशतेजसः अभावः एव तदपि सामान्य अभावः एव तमः। नीलं तमः चलति इति उच्यते खलु इत्युक्ते यदा प्रयाणसमये यानस्थानां वृक्षाः धावन्तीव दृश्यते खलु तथैव अत्रापि करदीपं यदा वयं गृहीत्वा अग्रे गच्छामः तमः चलति इति प्रतीयते किन्तु भ्रमः एव, तत्तु सत्यं नास्ति। तमः चलति इति नास्ति। तदैव आलोकसहकृतचाक्षुषप्रत्यक्षाभावात् तत्र रूपवद्द्रव्यं नीलरूपम् अस्ति इत्यपि भ्रमः एव, तत्रापि सत्यं नास्ति। अतः नवद्रव्याणि एव इति सिद्धम् इति नैयायिकानां वादः। धन्यवादाः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।